अथ श्री ऋषय ऋषयऊचुः सर्वशास्त्रार्थतत्त्वज्ञ सर्वलोकोपकारक वयम् चातिथयः प्राप्ता आतिथेयोऽसि सुब्रत ज्ञानदानेन संसारसागरात् कलौ कलुषचित्ताये नराः पापरताः सदा केन स्तोत्रेण मुच्यन्ते सर्वपातकबन्धनैः इष्टसिद्धिकरम् पुण्यम् दुःखदारिद्र्यनाशनम् सर्वरोगहरम् स्तोत्रम् सूतनो वक्तुमर्हसि श्रीसूतौ वाच शृणुध्वम् ऋषयः सर्वे नैमिषारण्यवासिनः तत्त्वज्ञानतपोनिष्ठाः सर्वशास्त्रविशारदाः स्वयम्भुवा पुरा प्रोक्तम् नारदा तदहम तदहं संप्रव्या कौतूहल यदि ऋषय ऊचु ब्रह्मा नारदा महात्मने सूतपुत्र महाभाग्हसी सांत श्रीसूतौ उवाच दिव्यसिंहासनासेन सर्वदेवैरभिष्टुतम् साष्टाङ्गप्रणिपत्यैनम् ब्रह्माणम् भुवनेश्वरम् नारदः परिपाप्रच्छताञ्जलिरुपस्थितः नारदौ वाचो लोकनाथसुरश्रेष्ठ सर्वज्ञ करुणाकर षण्मुखस्य स्तोत्रं स्तोत्रम् पावनम् पापनाशनम् धातस्त्वम् पुत्रवात्सल्यात्तद्वद प्रणताय मे उपदिश्यतु माम् देव रक्ष रक्ष कृपानिधे ब्रह्मोवाच शृणु वक्ष्यामि देवर्षे स्तबराजमिमम् परम् मातृकामालिकायुक्तम् ज्ञानमोक्ष सुखप्रदम् सहस्राणि च नामानि षण्मुखस्य महात्मनः यानि नामानि दिव्यानि दुःखरोगहराणि च तानि नामानि वक्ष्यामि कृपया त्वयि नारद जपमात्रेण सिद्ध्यन्ति मनसा चिन्तितान्यपि मुत्र परम् भोगम् लभते नात्र संशयः इदम् स्तोत्रम् परम् पुण्यम् कोटियफल सन्देहोत्र कर्तव्य शुणु मे सुब्रह्मण्य सहस्रनाम स्तोत्र अशुब्रह्म्य ब्रह्मा ऋषिः ब्रह्म ऋषि सुब्रह्मण्यो देवता शरजन्मा इति बीजम् शक्ति धरो क्षय इति शक्तिः कार्तिकेय इति कीलकं क्रौंचं भेदीत्यर्गलं शिखि इति कवचं क्षणमुख इति ध्यानं श्री सुब्रह्मण्य प्रसाद सिद्धर्थे जपे विनियोगः ध्यानं ध्यायेत् षण्मुखमिन्दुकोटिसदृशम् रत्नप्रभाशोभितम् वालार्कद्युति षट्किरीटविलसत्केयूरहारान्वितम् कर्णालम्बितकुण्डलप्रविलसद्गण्डस्थलाशोभितम् काञ्चीकङ्कणकिङ्किणीरवयुतम् शृङ्गारसारोदयम् ध्याये दीप्सितसिद्धिदं शिवसुतम् श्रीद्वादसाक्षं गुहम् हेटं कुक्कुटमङ्कुशं च वरदम् पाशं धनुश्चक्रकम् वज्रं शक्तिमसिं च शूलमभयम् दोर्भिर्धृतम् षण्मुखम् देवम् चित्रमयूरवाहनगतम् चित्राम्बरालङ्कृतम् अथ सुब्रह्मण्यसहस्रनामस्तोत्रम् अचिन्त्यशक्तिरनघ स्क्षोभ्यस्त्वपराजितः अनाथ वत्सलो मोघस्त्वशोकोऽप्यजरोभयः हत्युदारो ह्यगरस्त्वग्रगण्योऽद्रिजासुतः अनन्तमहिमापारोऽनन्तसौख्यप्रदोऽव्ययः अनन्तमोक्षदो नादिरप्रमेयोक्षरोच्युतः अकल्मषोऽभिरामोऽग्र धुर्यश्चामितविक्रमः अनाथनाथो ह्यमलो ह्य प्रमत्तो मरप्रभुः अरिन्दमोऽखिलाधारस्त्वणिमादिगुणोऽग्रणीः अचञ्चलो मरस्तुल्यो ह्यकलङ्को मिताशनः अग्निभूरनवद्याङ्गो ह्यद्भुतोऽभीष्टदायकः अतीन्द्रियो प्रमेयात्मा ह्यदृश्योऽव्यक्तलक्षणः आपद्विनाशकस्त्वार्य आढ्य आगमसंस्तुतः आर्तसंरक्षणस्त्वाद्य आनन्दस्त्वार्य आश्रितेष्टार्थवरद आनन्द्यार्थफलप्रदः आश्चर्यरूप आनन्द आपन्नार्तिविनाशनः इभ वक्त्रानुजस्त्विष्ट इभासुरहरात्मजः इतिहासश्रुतिस्तुत्य इन्द्रभोगफलप्रदः इष्टापूर्तफलप्राप्तिरिष्टेष्टवरदायकः इहामुत्रेष्टफलद इष्टदस्त्न्द्रवन्दितः ईडनीयस्त्वीषपुत्र ईप्सितार्थप्रदायकः ईतिभीतिहरश्चेड्य ईषणात्रयवर्जितः उदारकीर्तिरुद्योगी चोत्कृष्टोरुपराक्रमः उत्कृष्टशक्तिरुत्साह उदारश्चोत्सवप्रियः उज्जृम्भ उद्भवश्चोग्र उदग्रश्चोग्रलोचनः उन्मत्त उग्रशमना, उद्वेगघ्नोरगेश्वरः उरुप्रभावश्चोदीर्ण उमापुत्र उदारधीः ऊर्ध्वरेतः सुतस्तूर्ध्वगतिदस्तूर्जपालकः ऊर्जितस्तूर्ध्वगस्तूर्ध्व ऊर्ध्वलोकैकनायकः ऊर्जिवानूर्जितोदार ऊर्जितोर्जितशासनः ऋषिदेवगणस्तुत्य ऋणत्रयविमोचनः ऋजुरूपो ऋजुकर ऋजुमार्गप्रदर्शनः ऋतम्भरो हृजुप्रेत ऋषभस्त्रिद्धिदस्त्रितः लुलितोद्धारको लूतभवपाशप्रभञ्जनः एणाङ्कधर सत्पुत्र एक एनोऽविनाशनः ऐश्वर्यदश्चैन्द्रभोगी चैतिह्यश्चैन्द्रवन्दितः ओजस्वी चौषधिस्थान मोजोदश्चौदन प्रियः औदार्यशील औमेय औग्र औन्नत्यदायकः औदार्य औषधकर औषधम् चौषधाकरः अंशु शुमालीड्य अम्बिकातनयोन्नदः अन्धकारिसुतोस्त्वन्धारि चाम्बुजलोचनः अस्तमायोमराधीशो ह्यः स्पष्टोऽस्तोकपुण्यदः हस्तामित्रोऽस्तरूपश्चास्खलत् सुगतिदायकः कार्तिकेयः कामरूपः कुमारः क्रौञ्चदारणः कामदः कारणम् काम्यः कमनीयः कृपाकरः काञ्चनाभः कान्तियुक्तः कामप्रदः काम कविः कीर्तिकृत्कुक्कुटधरः कूटस्थः कुवलेक्षणः कुङ्कुमाङ्गः क्लमहरः कुशलः कुक्कुटध्वजः कृशानुसम्भवः क्रूरः क्रूरघ्नः कलितापहृत् कामरूपः कल्पतरुः कान्तः कामितदायकः कल्याणकृत्क्लेशनाशः कृपालुः करुणाकरः करुणा करुणा करुणा। कलुषघ्न क्रियाशक्ति कठोर कवचीते कोमलांग कुे कुत्त कलाधर ख्या खेटधर खड्गी खट खट्वांगी खल निग्रह ख्यातिद खेचरेशः ख्यातेहः खेचरस्तुतः खरतापहरः स्वस्थः खेचरः खेचराश्रयः खण्डेन्दुमौलितनयः खेलः खेचरपालकः खस्थलः खण्डितार्कश्च खेचन पूजि गांगेयो गिरीजुत्रो गणनाथनुजो गुह गोपता गीर्वाण संस्य गुणाती तो गुहाश्रय गतिप्रदो गुणनिधि गंभीर गिरीजात्मज गूढरूपो गदहरो गुणाधीशो गुणाग्रणीः गोधरो गहनो गुप्तो गर्वघ्नो गुणवर्धनः गुह्यो गुणज्ञो गीतिज्ञो गतातङ्को गुणाश्रयः गद्यपद्यप्रियो गुण्यो गोस्तुतो गणनीय गणनीयचरित्रश्च गतक्लेशो गुणार्णवः घूर्णिताक्षो घृणिनिधि घनगम्भीरघोषणः घण्टानादप्रियो घोषो घोराघौघविनाशनः घनानन्दो घर्महन्ता घृणावान् घृष्टिपातकः घृणी घृणाकरो घोरो घोरदैत्यप्रहारकः घटितैश्वर्यसन्दोहो घनार्थो घनसङ्क्रमः चित्रकृच्चित्रवर्णश्च चञ्चलश्च पलद्युतिः चिन्मयश्चित्स्वरूपश्च चिरानन्दश्चिरन्तनः चित्रकेलिश्चित्रतरश्चिन्तनीयश्च मत्कृतिः चोरघ्नश्चतुरश्चारुश्चामीकरविभूषणः चन्द्रार्ककोटिसदृशश्चन्द्रमौलितनूभवः छादिताङ्गश्छद्महन्ता छेदिताखिलपातकः छेदीकृततमःक्लेश्छद्रीकृतमहायशाः छादिता शेषसन्तापश्चरितामृतसागरः छन्नत्रैगुण्यरूपश्च छाते हिन्न संशय छंदोमय छंदगामी छिन्नपाश्छिश्छद जगद्धि जगत्पूज्यो जगज्ज्येष्ठो जगन्म जनको जाहवी सूनुर्जिता मित्रो जगद्गु जयी जितेन्द्रियो जैत्रो जरामरणवर्जितः ज्योतिर्मयो जगन्नाथो जगज्जीवो जनाश्रयः जगत्सेव्यो जगत्कर्ता जगत्साक्षी जगत्प्रियः जम्भारिवन्द्यो जयदो जगज्जनमनोहरः जगदानन्दजनको जनजाड्यापहारकः जपाकुसुमसङ्काशो जनलोचनशोभनः जन जनेश्वरो जितक्रोधो जनजन्मनिवर्हणः जयदो जंतुता पग्नो जितदैत्य महाब्रज़ जितमायो जितक्रोधो जितसंगो जनप्रिया जनजानिल महाबेगो जारिता शेषपातक हो जरजरी कितदैत्य उगो झल्लरीवाद्य सम्प्रियः ज्ञानमूर्तिर्ज्ञानगम्यो ज्ञानी ज्ञानमहानिधिः टङ्कारनृत्तविभवः टङ्कवज्रध्वजाङ्कितः टङ्किताखिलोकश्च टङ्कितैनस्तमो रविः दंबरा प्रभावों डंभो दंबों दंमरु का प्रिया दंमरों त कटा संदा ढालिता सूरसंकुला ढाऊ किता विघ्नेश्वरानुजः तत्त्वज्ञस्तत्त्वगस्तीव्रस्तपोरूपस्तपोमयः त्रयेमयस्त्रिकालज्ञस्त्रिमूर्तिस्त्रिगुणात्मकः त्रिदशेषस्तारकारिस्तापघ्नः स्तापसप्रियः तुष्टिदस्तुष्टिकृत्येक्ष्णस्तपोरूपस्त्रिकालवित् स्तोतास्तव्यः स्तवप्रीतः स्तुतिः स्तोत्रम् स्तुतिप्रियः स्थितः स्थायी स्थापकश्च स्थूलसूक्ष्मप्रदर्शकः स्थविष्ठः स्थविरः स्थूलः स्थानदः स्थैर्यदः स्थिरः दान्तो दयापरो दाता दुरितघ्नो दुरासदः दर्शनीयो दयासारो देवदेवो दयानिधि दुराधर्षो दुर्विगाह्यो दक्षो दर्पणशोभि दुर्धरो दानशी द्वादशाक्षो दानशीलच द्वादाक्षो दिषडभुजर्ण दिषड्बादीन संतापनाशन देवो दिव्यो दिव्यातिर्दम दीर्घवृत् दीर्घबादीर्घदृष्टिर्दिवस्पति दंडो दमयिता दर्प दव सिंहो दृढ़व्रत दुर्लभो दुर्गमो दीप्तो दुष्प्रेक्ष्यो दिव्यम्डन दुरोदरघ्नो दुखघनो दुरारिघ्नो दिशाम्पदिः दुर्जयो देवसेनेशो दुर्ग्येयो दुरतिक्रमः दम्भो दृप्तश्च देवर्षिर्दैवज्ञो दैवचिन्तकः धुरन्धरो धर्मपरो धनदो धृतिवर्धनः धर्मेशो धर्मशास्त्रज्ञो धन्वी धर्मपरायणः धनाध्यक्षो धनपतिर्धृतिमान् धूत किल्विषः धर्महेतुर्धर्मशूरो धर्मकृद्धर्मविद् ध्रुवः धाता धीमान् धर्मचारी धन्यो धुर्यो धृतव्रतः नित्योत्सवो नित्यतृप्तो निर्लेपो निश्चलात्मकः निरवद्यो निराधारो निष्कलङ्को निरञ्जनः निर्ममो निरहङ्कारो निर्मोहो निरुपद्रवः नित्यानन्दो निरातङ्को निष्प्रपञ्चो निरामयः निरवद्यो निरीहश्च निर्दर्शो निर्मलात्मकः नित्यानन्दो निर्जरेषो निस्सङ्गो निगमस्तुतः निष्कण्टको निरालम्बो निष्प्रत्यूहो प्रतियो हो निरुद्भवा नित्यो नियतकल्याणो निर्बीकल्पो नेता निधर नई निराकारो नदी सुधा पुलिंध कन्यारा मना पुरुजित परम प्रिया प्रत्यक्षमूर्तिः प्रत्यक्षः परेशः पूर्णपुण्यदः पुण्याकरः पुण्यरूपः पुण्यः पुण्यपरायणः पुण्योदयः परं ज्योतिः पुण्यकृत् पुण्यवर्धनः परानन्दः परतरः पुण्यकीर्तिः पुरातनः प्रसन्नरूपः प्राणेशः पन्नगः पापनाशनः प्रणतार्तिहरः पूर्णः पार्वतीनन्दनः प्रभुः पूतात्मा पुरुषः प्राणः प्रभव पुषोत्तम प्रसन्न परमस्पष्ट पर पिवृढ़ पर परमात्मा परब्रह्म परार्थ प्रियदर्शन पवित्र पुष्टिद पूर्ति पिंगल पुष्टिवर्धन ी पाशर प्रमत्ताशिशक पावन पावक पूज्य पूर्णानंद परुष्क प्रवर पूर्व पितृभक् प्राणद प्राणीजनक प्रदिष्टः पावकोद्भवः परब्रह्मस्वरूपश्च परमैश्वर्यकारणम् परर्धितः पुष्टिकरः प्रकाशात्मा प्रतापवान् प्रज्ञापरः प्रकृष्टार्थः पृथुः पृथुपराक्रमः फणीश्वरः फणिवरः फणामणिविभूषणः फलदः फलहस्तश्च फुल्लाम्बुजविलोचनः फडुच्चाटितपापौघः फणिलोकविभूषणः बाहुलेयो बृहद्रूपो बलिष्ठो बलवान् बलि विष्णुरूपश्च बुद्धो बुद्धिमताम्बरः बालरूपो ब्रह्मगर्भो ब्रह्मचारी बुधप्रियः बहुश्रुतो बहुमतो ब्रह्मण्यो ब्राह्मणप्रियः बलप्रमथनो ब्रह्मा बहुरूपो बहुप्रदः बृहद्भानुतनूद्भूतो बृहत्सेनो बिलेशयः बहुबाहुर्बलश्रीमान् बहुदैत्यविनाशकः बिलद्दरालस्थो बृह्शक्तिधनुर्धर बकदुतिमा बृहद बृहद्धनु भव्यो भोगीश्वरो भाव्यो भवनाशो प्रिय भक्तिगम्यो भयहरो भावज्ञो भक्तसुप्रियः भुक्तिमुक्तिप्रदो भोगी भगवान् भाग्यवर्धनः भ्राजिष्णुर्भावनो भर्ता भीमो भीमपराक्रमः भूतिदो भूतिकृद्भोक्ता भूतात्मा भुवनेश्वरः भीकरो भीष्मो भावकेष्टो भवोद्भवः भवतापप्रशमनो भूतभावनः भोज्यप्रदो भ्रान्तिनाशो भुवनाश्रयः भूरी प्रजो भद्रो भजनीष महासेनो महोदारो महाशक्तिर्म्युति महा महाबुद्धिर्मी महा महोत्साहो महाबल महाभोगी महामायी मेधावी मेखली महान् मुनिस्तुतो महामान्यो महानन्दो महायशाः महोर्जितो माननिधिर्मनोरथफलप्रदः महोदयो महापुण्यो महाबलपराक्रमः मानदो मतिदो माली मुक्ता माला विभूषणः मनोहरो महामुख्यो महर्द्धिर्मूर्तिमान्मुनिः महोत्तमो महोपायो मोक्षदो मङ्गलप्रदः मुदाकरो मुक्तिदाता महाभोगो महोरगः यशस्करो योगयो निर्योगिष्ठो यमिनाम्बरः योगपुरुषो योग्यो योगनिधिर्यमी यतिसेव्यो योगयुक्तो योगविद्योगसिद्धिदः यन्त्रो यन्त्रे च यन्त्रज्ञो यन्त्रवान्यन्त्रवाहकः यातनारहितो योगी योगीशो वरः रमणीयो रम्यरूपो रसज्ञो रसभावनः रञ्जनो रञ्जितो रागी रुचिरो रुद्रसम्भवः रणप्रियोरणोदारो रागद्वेषविनाशनः रुचिरो रम्यो रूपलावण्यविग्रहः रत्नाङ्गदधरो रत्नभूषणो रमणीयकः रुचिकृद् रञ्जितो रोगनाशनः राजीवाक्षो राजराजो रक्तमाल्यानुलेपनः राजद्वेदागमस्तुत्यो रजः सत्त्वगुणान्वितः रजनीशकलारम्यो रत्नकुण्डलमण्डितः रत्नसन्मौलिशोभाढ्यो रणन्मञ्जीरभूषणः लोकैकनाथो लोकेशो ललितो लोकनायकः लोकरक्षो लोकशिक्षो लोकलोचनरञ्जितः लोकबन्धुर्लोकधाता लोकत्रयमहाहितः लोकचूडामणिर्लोकवन्द्यो लावण्यविग्रहः लोकाध्यक्षस्तु लोकोत्तरगुणान्वितः वरिष्ठो वरदो वैद्यो विशिष्टो विक्रमो विभुः विबुधाग्रचरो वश्यो विकल्पपरिवर्जितः विपाशो विगतातङ्को विचित्राङ्गो विरोचनः विद्याधरो विशुद्धात्मा वेदाङ्गो विबुधप्रियः वचस्करो व्यापकश्च विनयान्वितः विद्वत्तमो विरोधिघ्नो वीरोगतरागवान् वीतभावोऽ विनीतात्मा वेदगर्भो वसुप्रदः विश्वदीप्तिर्विशालाक्षो विजितात्मा विभावनः वेदवेद्यो विधेयात्मा वीतदोषश्च वेदवित् विश्वकर्मा वीतभयो वागीशो वासवार्चितः वीरध्वंसो विश्वमूर्तिर्विश्वरूपो वरासनः विशाखो विमलो वाग्मी वेदधरो वटुः वीरचूडामणिर्वीरो विद्येशो विबुधाश्रयः विजये विनये वेत्ता रीयान्वीजा वसु वीरघ्नों विज्वरो वेद्यो वेगवान्वीयवान्वशी वरशीलो वरगुणो विशोको वज्रधारक शरजन्मा जन्मा शक्तिधर शत्रुघ शिखिवाहन श्रीमा शिष्ट शुचिशु शाश्वत श्रुति सागर शुभद शर्म शिष्टे शुभलक्षण शांद शूलधर श्रेष्ठ शुद्धात्मा शंकरः शिवः शितिकण्ठात्मजः शूरः शान्तिदः शोकनाशनः शार्मातुरः शणमुखश्च षड्गुणैश्वर्यसंयुक्तः षटचक्रस्थः षडूर्मिग्नः षडङ्ग श्रुतेपारगः ष्भिष्क्रमृतिपारग्वर्गदाता ष्रीवरिघ्न षडाश्रय षिरीटधधर श्रीमा षाधार्चक्रम षकोण मध्य निलय षण्डत्वपरिहारकः सेनानीसुभगः स्कन्दः सुरानन्दः सतां गतिः सुब्रह्मण्यः सुराध्यक्षः सर्वज्ञः सर्वदः सुखी सुलभः सिद्धिदः सौम्यः सिद्धेशा हा, सिद्धिसाधना हा, सिद्धार्था हा, सिद्धसंकल्पा हा, सिद्धसाधु सूर्य श्वरा हा, सुभुजा सुधापति स्वयं ज्योति स्वयंभू सर्वतो मुखः समर्थः सत्कृतिः सूक्ष्मः सुघोषः सुखदः सुहृत् सोप्रसन्नः सुरश्रेष्ठः सुशीलः सत्यसाधकः संभाव्यः सुमनाः सेव्यः सकला गमा पारगह सुव्यक्ता सचिदा नंदा सुबीरा सुजना श्राया सर्वलक्षण संपन्ना सदा मृष्टान सुधा सुमति सत्यन विनाशन सर्वुख प्रशमन सुकुम सुलोचन सुग्रीव सुधृति सार सुराराध्य सुविम सुरारिघन स्वर्णवर्ण सर्पराज सदाशुचि सप्तार्चिर्भू सुरवर सर्वायुध विशारद हस्तिचर्मांसुत हस्तचित्रायुधधरो हृताघो हसीतान हेम भूषो हरिवर्णष्टिदोह्रृष्टिवर्धन हेमाद्रिध्वंसूपो हूंकार हत किश हिमाद्रिजाता तनुजो हरिकेशो हिण्मय हृद्यो हृष्टो हरिसखो हंसो हंसगतिर्हभिः हिरण्यवर्णो हितकृद् हर्षदो हेमभूषणः हरप्रियो हितकरो हतपापो हरोद्भवः क्षेमदः क्षेमकृत्क्षेम्यः क्षेत्र क्षावर्जि क्षेत्रपाल क्षमाधार क्षेम क्षेत्र क्षमा करुद्रघ्न क्षातिद क्षेत्र क्षमा क्षितिष क्षमाश्रय क्षाताघ क्षिधर क्षीण संरक्षण क्षमा क्षणंगुरस घनशोभिपर्दक क्षितिथतनया मुख भास्कर क्षता क्षर क्षंता क्षतदोष क्षमा निधि क्षापिताखखिलसन्तापः क्षपानाथ समाननः फलश्रुतिः इति नाम्नाम् सहस्राणि षण्मुखस्य च नारद यः पठेच्छृणुयाद्वापि भक्तियुक्तेन चेतसा सद्योमुच्यते पापैर्मनोवाक्काय सम्भवैः आयुर्वृद्धिकरम् पुंसाम् स्थैर्यवीर्यविवर्धनम् वाक्येनैकेन वक्ष्यामि वाञ्छितार्थम् प्रयच्छति तस्मात्सर्वात्मना ब्रह्मन्नियमेन जपेत जपेत्सुस्कांदे महापुराणे ईश्वर प्रोक्ते ब्रह्म नारद सहस्रनाम षणसहस्रनामस्त्र संपूर्णम्